प्रभुचमे भगुचमे भोयस्तमे नंचमे पोनुदरंचमे किदिस्तमे पूयवास्तमे नंचमे क्षुस्तमे देहेस्तमे यवास्त मासास्तमे इलास्तमे मुक्यास्तमे खल्वास्तमे गोधूमास्तमे मसुरास्तमे प्रियंकवस्तमे नवस्तमे श्यामाका दीर्घस्तम ओषधयस्तमे कृष्णवत्यञ्जमे कृष्णवत् ग्राम्यास्तमे प्रसवारण्यास्तयज्ञेन कल्पन्त वृत्तञ्चमे वित्तिष्टमे भूतिष्टमे वसुजमे वसतिष्टमे कर्मदमे शक्तिष्टमे स्थस्तमये मस्तमयितिष्टमे गतिष्टमे अग्निष्टमयीन्द्रस्तमे सोमस्तमयीन्द्रस्तमे सहिताचमयीन्द्रस्तमे सरस्वतीचमयीन्द्र ओषाचमयीन्द्रस्तमे बृहस्पतिस्तमे मित्रस्तमयीन्द्रस्तमे वरुणस्तमयीन्द्रस्तमे वृत्ताचमयीन्द्रस्त ध्याताचमयीन्द्रस्तमे विष्णुस्तमयीन्द्रस्तमे श्रिणौ च मयीन्द्रस्तमे मरुदस्तमयीन्द्र विश्वे च मे देवा इन्द्रस्तमे पृथिवी च मयीन्द्रस्तमे अन्तरिक्ष इन्द्रस्तमे द्यौस्तमयीन्द्रस्तमे दिशस्तम मूर्धा च
उषातमयीन्द्रस्तमे प्रजापतिस्तमयीन्द्रस्तमे मेधिपतिस्तम उपास्तमेन्तर्यामस्तमयीन्द्रवायवस्तमे मैत्रावरुणस्तमे श्रीनस्तमे प्रतिप्रस्थानस्तमे शुक्रस्तमे मञ्चीजमहाग्रहीण वैश्वदेवस्तमे ध्रुवस्तमे वैश्वानरस्तमे ग्रहास्तमे ऋतिग्राश्चास्मैन्द्राग्निस्तमे वैश्वदेवस्तमे मरुत्वदीयास्तमे माहेन्द्रस्तमहादित्यस्तमे सावित्रस्तमे सारस्वतस्तमे पौष्णस्तमे पात्नीवदस्तमे हार्योधनस्तमे इत्थस्तमे बर्हिस्तमे वेदिस्तमे धिष्णियास्तमे सदस्तमे समसास्तमे ग्रावानस्तमे सर्वस्तमो प्रवास्तमे सितवने द्रौणकलशस्तमे वायव्यानितमे भूतवृत्सम अधवनीयस्तमाग्ने धन्दमे हविग्धान गृहास्तमे तदस्तमे प्रौढाशा पसदास्तमे वभृतस्तमे सकाकारस्तमे अग्निस्तमे घर्मस्तमे अर्कस्तमे सूर्यस्तमे प्राणस्तमे स्वमेधस्तमे पृथिवीतमे दिदिस्तमे द्योष्टमे सक्परि गलयो दिशस्तमे येन कल्पन्तामृतमे असामतमे सोमस्तमे सुस्तमे दीक्षातमे तपस्तमे ऋतुस्तमे रञ्जमे होरात्रियोर्विष्ट्य बृहत्रसन्तरे येन कल्पिता गर्भास्तमे वत्सास्तमे द्विस्तमे त्रिवीतमे द्वितीयवात्तमे द्वितीयोहि पंचाविस्तमे पंचावीतमे त्रिवत्सस्तमे त्रिवत्सा दुर्यवात्तमे दुर्योहितमे पुष्टवात्तमे पुष्टोहि उक्षातमे वसातमे ऋषभस्तमे वेहत्तमे ड्वाञ्च धेनुस्तमहायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां ध्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रे यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां तिस्रस्तमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदश एकविंशतिस्तमे त्रयोविंशतिस्तमे पञ्चविंशति सप्तविंशतिस्तमे नवविंशतिस्तमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतुस्रस्तमे द्वादशतमे षोडशतमे विंशतिस्तमे चतुर्विंशतिस्तमे अष्टाविंशतिस्तमे द्वात्रिंशत्तमे सत्रिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे वासश्च प्रसवश्च क्रतुश्च सुवस्तमो जातविस्मयश्चान्त्यायनश्च तश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवोर्मनोर्यज्ञने बृहस्पतिरुत्साहस विश्वे देवासोक्तवाच पृथिवीम मामायकं श्रीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुश्रोभेण्यामनुष्ये सम्मा देवावन्तु शोभायै पितरो मदन्तु ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादे सभोगिं विश्वतो वृत्वा अद्य तिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यस्य भव्यम् उदामृतस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायाकस्तपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदे पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं विक्रामते शासनानशने अभि तस्मात् विराडजायत विराजोऽधिपुरुषः सदातोऽत्यर्चत पश्चाद्भूमिमसो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यादिराज्यम् येष्मयुत्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवायत्यज्ञं तन्वानाः अवध्नन् पुरुषं पशुं तै यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्ता साध्यार्षयस्तये तस्मात् यज्ञात् सर्वौतः संभृतं बृहदाज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्तये तस्मात् यज्ञात् सर्वौतः ऋजः सामानि जग्निरे छन्दांसि जग्निरे तस्मात् यजुस्तस्मात् जायत महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदने यथास्ते
धाता पुरस्ताद्यमुदादहारा शक्रप्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वानमृते भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रसमान्यासन् देहनादं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः सम्बोधप्रसव्येतु सा विश्वकर्मणः समवर्तदाधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषः स विश्वमादामग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृते भवति नान्यः पन्था विद्यते जनाय प्रजापतिस्तरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः यद्दैवं ब्राह्मणो विद्यात् तस्य देवाशन्वसे श्रीस्तदे लक्ष्मीस्तपत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याक्तम् इष्टं मनुषाणा अवं मनुषाणा सर्वं मनुषाणा सहस्रशीर्षं देवं विश्वाक्ष विश्वसम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वपदपरमान् नित्यं विश्वन्नारायणं हरिं विश्वमेधेदं पुरुषस्तद्विश्वोपजीवते पतिं विश्वस्यात्मेश्वरं शाश्वतकं शुभमश्रुतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ध्यानं नारायणः परः दृश्यते श्रूयते वा अन्तर्बहिर्जगत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रे विश्वसम्भुवं पद्मकोशप्रतीकामृतं हृदयन्ताभ्यतोमुखम् अधो नित्याविदस्यान्तेनाभ्यः उपरि तिष्ठति बालमादाकुलं भाति विश्वस्यामिधनं महते सन्ततगुं शिलाभिस्तुलं भक्त्यागोदतं दिवं तस्यान्ते शिरगुं सूक्ष्मं नमपिण्डपिण्डं तस्य मध्ये विश्वाच्चिर्विश्वतो मुखः शोभ्रमुद्विभजं तिष्ठन्नाहारमजरः कविः हृदयकोद्भवदस्याति रश्मयस्तस्य सन्तता सन्तापयदश्वं देहमापादनमस्तकः तस्य मध्ये वह्निशिखा नीलोर्ध्वाव्यवस्थितः नीलतो यथमध्यस्तात् विद्युल्लेखेमुपास्मरः नीवादशोकवर्धन्वी पीताभास्पद्यरूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः ब्रह्मददिवः ऋतेन्द्र सोऽक्षरः परमस्वराट् हृदगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेगं विरूपाक्ष विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नकं वीर्याणि प्रबोधयः पार्थिवानि धमेदजागुं श्रियोस्कभायुत्तरस्तहस्तं विनक्रमाणस्त्रेणो जायो विष्णोरराटमसि विष्णो पृष्ठवसि विष्णो स्नप्ते स्थो विष्णो स्यूरसि विष्णो ध्रुवमसि विष्णो विष्णवे त्वा ओम शांति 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 जातवेदसे सुनवाम सोममर्हति यतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानावेरसिद्धृताद्यग्निः तामग्निवर्णां तपसा ज्वलन्ति वैरोजनीं कर्मफले तुष्टां दुर्गां देवीं शरणमः प्रपद्ये सुतरसि तरसे नमः त्वं पारयानव्यो अस्मान् स्वस्तिभिरति विश्वा स्वीबहुलान उर्भवतो यशयोः विश्वानिनो दुर्गातवेदस्सिन्धुन् दुरिदातिपरिषे अग्ने अत्रिवन्मनसा कृणोऽस्माकं बोध्यविदानूना प्रदनादिदकं सहमानमुग्रमभ्ये परमासुधस्तात्
तनः परिषदधिदिन्दानि विश्वाक्षामग्देवो अतिदुरिताग्निः रत्नोषिकमेभ्यो धरेषु सनात् सहोदामभ्यस्य सत्सि स्वाञ्चाग्ने जन्मं विप्रयस्वात्मभ्यर्थसो भगवाय जुष्वा गोभिरजुष्टमिहितोषिकन्दवेन्द्रविष्णोरुसञ्चरेम आगस्य पृष्ठमपि सम्पसामैष्णवीं लोकैकमाजयन्ता कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं गणपकामिनीं यस्यां हिरण्यं विद्येयं रामश्वं पुरुषानहम् अश्वपूर्वां प्रथमध्यामस्तिनादप्रबोधिनी श्रियं देवीमुपक्मये श्रीर्मा देवीं सदा तां सोऽस्मितां हिरण्यप्राकारामाद्रां ज्वलन्तीं दत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपक्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदृष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्नेन शतां पान्द्रणे आदित्यवर्णे तपसोऽधिदातो वनस्पतिस्तवक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायाश्च भाग्या अलक्ष्मीः उपैरुमां देहसः कीर्तिश्च मणिना सह लक्ष्मीर्नाशयाम्यहम् अभूतिमसमध्यन्तः धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शन्नो मित्रश्यं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवादिशं ऋतमवादिशं सत्यमवादिशं तन्मावीत् तद्वक्तारमावीत् आवीन्माम् आवीत् वक्तारम् ॐ शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तमस्तु मा विद्विषावहै ॐ शान्तिः नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचस्पतये नमर्षिभ्यो मन्त्रगद्भ्यो मन्त्रपदिभ्यो मामामृषयो मन्त्रकृतो मन्त्रहृदयः परात् माहर्षीन् मन्त्रकृतो मन्त्रपति परातां वैश्वदेवीं वाचमुद्यासकं शिवामदस्तां दुष्टा देवेभ्यः शर्ममेद्यौ शर्म विश्वमिदं जगते शर्मचन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणम प्रजायै पशूनां भूयास प्राणापानौ मृत्योर्मापाल् प्राणापानौ मामाकृष्ट मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवति देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः तच्छंयोरावृणीमहे गातुं यज्ञपदये देवी स्वस्तिरस्तु नः ऊर्ध्वन्दिगासु भेषजं शन्नो स्तुत्विपदे
सञ्चतुष्पदे ॐ शान्तिः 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 सत्यो जाताय वै नमो नमः भवे भवे माति भवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्र नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमः बलप्रमथनाय नमः सर्वभूतदं नमो मनोन्मनाय नमः अघोरेभ्यो दघोरे घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते यस्तुरुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपदये अम्बिकापदये उमापदये पशुपदये नमो नमः प्राणेशिरकृत्तिवासाः प्रिनाकी ईशानो देवस्नः युद्धधातु तस्मै जुहोम्यविशाखृतेन विभ्राजमानः शरीरस्य मध्याद्रोजमा धर्मरुजुर्यागात् समुत्पिबाधानपनद्य घोरानि आयुषेण घृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भ यमो दधात् पुरुरूपं जयन्ता सुवर्णरम्भं ग्रहमध्यमद्यं मायुष तर्पयामो घृतेन श्रियं लोपलाम्बिकां कां षष्ठीं जयामीन्द्रसेने नेद्युदाहुः तां विद्यां ब्रह्मयोनिगुं स्वरूपान्याय तर्पयामो घृतेन क्षायिन्यः सर्वयोन्यस्य योन् सहस्रशो विश्वरूपा विरूपाः सोनवः सर्वदयस्य युज्यायुषेण घृतमिदं दुषन्ताम् दिव्यागना बहुरूपा पुराणाः प्रमत्रन्तु वीरान् तेभ्यो जोहोमि बहुधा कृतेन मानप्रजा भीरुसोमोत वीरान् एकः पुरस्तादिदं बभूव यतो बभूव भुवनस्य गोपाः यमप्रेति भुवनगुं साम्बराय स नो हविर्घृतमिहायुषे तु देवः असो रुद्रानादित्यान् मरुतोधसाज्य नृभो नित्यान् गन्धर्वागस्थ विश्वान् भृगोन् सर्पागस्ताङ्गिरथोज सर्वा घृतगुं हुत्वा स्वायुष्य महयाम शश्वते विष्णोत्पन्नो अन्तमशर्म यत्सदहन्त्या पदे धारामुदत्सदौ चन्द्रकृते अक्षीताम् पवदां मातरिस्वादन्नस्तपति सूर्यः अहानि सम्भवन्तु नस्तकं रात्रिः प्रतिधीयतां समुषानो व्यच्छतु समादित्योदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती माधेव्योमसन्दृशे क्रीडायैवास्तु शिवास्तु मद्वास्तु मन्तो भूय समावात्सोऽस्मैक्यवा स्वस्तु भूय स्योऽस्मान् देशयन्त वयन्ति स्मः आसि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाच्छिस्मैक्य प्रतिष्ठस्य भूय त्योऽस्मान् देशयन्त वयन्ति स्मः अवाहि भेषजं विवादवाहि यत्र वः त्वं हि विश्वभेषजो देवाना दूतय्यसे स्वामिमो वातो वाता सिन्धोरापरापदः दक्षं मे अन्या वातु परान्यो वातृयत्तपः एततो वाचदे गृहे मृदस्य निधर्षितः ततो नो देहि देवसे ततो नो देहि भेषजं ततो नो वह आवह वात आवातु भेषजं शम्भोर्मयो भोर्नो हृदे प्रणायोगुं सिदारिषते इन्द्रस्य गृहोऽस्यन् मा प्रपद्ये सहस्रास्वा सहैन्मे अस्ति तेन भूप्रपद्ये भुवप्रपद्ये सुवप्रपद्ये भूर्भुव सुवप्रपद्ये वायुं प्रपद्ये नान्तां देवतां प्रपद्ये मानमाखनं प्रपद्ये प्रजापते ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वतास्ते आवा स्वस्त्या स्वस्ति माञ्चया स्वस्त्या स्वस्ति मानसानि
प्राणापानौ मृत्यो मा पादं प्राणापानौ मामादिष्टं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधा मयि मेधां मयि प्रजा मयि इन्द्रियेन्द्रियं दधा मयि मेधां मयि प्रजा मयि सूर्यो धातो दधातो युभिरक्तुभिः परिपादमुत्थानरित्येभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहं मामदिति सिन्धु पृथिवीमुदद्योः शास्तां प्रतिष्ठापयामि सत्योजागृतवन्द्या सत्योदाताय वै नमो नमः भवे भवे नाति भवे भवस्वहां भवोद्भवाय नमः नमो ज्येष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमो बलाय नमो बलप्रमचनाय नमः सर्वभूतदमनः नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो एतस्य राज्यमाधत्ते यो राजा सन्राज्यो वा सोमेन यजते देवसुभावेतानि हवींसि भवन्ति एतावन्तो वै देवान् पुंसवाः एवास्मै सवान् प्रयच्छन्ति एनं पुनः स्तुवन्ति राज्याय देवसो राजा भवति सहस्राक्षरसहस्रपाते समोमिं विश्वतो भृत्वा अत्यधिष्ठ्यसाङ्गुणं पुरुष एवेदं सर्वं यद्भूतं यत् भव्यम् उदामृतत्वशेषानः यदन्येनाधिरोहते एतावानस्य महिमा अधोऽध्याय कृष्णपुरुषः पादोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्थौदे पुरुषः पादोस्येह भवात् पुनः अधो विश्वं विक्रामते शासनासने अभि तस्मात् विराजयत विराजो अभिभूषः स जातो अत्यरिष्यजा पश्चात् भूमिमचो पुरः नारिसा देवायज्ञमदन्वदा वसन्तो अस्याधिराज्यं भीष्मयज्ञश्चरद्धविः सप्तास्याजन्महृदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वानाः अपघ्नन् पुरुषं वसुम् यज्ञं वदेशे प्रोक्षन्ने पुरुषं भागमन्त्रगः तेन देवाय दन्तां साध्यार्दयस्तये तस्मात् यज्ञः सर्वभूतः वसोगश्चागश्चक्रेवायोज्ञाने आरण्याङ्ग्राम्याश्च ये तस्मात् यज्ञास्य